ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्ददमश्च यज्ञा च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्धं हरिरचापलम् तेजः क्षमा धृतिश्चौषम् द्रोहो नादमनातिमानिता भवन्ति सम्पदन् दैवी अभिजातस्य भारत दम्भो दर्भोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिधा जातस्य पार्थ सम्पदमाशुरी दैवी सम्पत् विमोक्षाय निबन्धाय सुरीमता माशु सम्पतन् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौषन्नाभिचाचक्र न सद्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः कामामाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयन्नान्तामुपाश्रिताः कामो भोगमबराये एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदं मध्यमया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि
कोऽन्योऽस्ति चतुर्षु मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्तः कामभोगेषु बदन्ति नरकेषु च आत्मसम्भाविधा सब्धा धनमानमदान्विता यजन्ते नाम यज्ञस्ते तम्भेना विधिपूर्वकम् अहङ्कारं फलं दर्पं कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु परद्विषन्थोऽभ्यसुखाय सुयाका तानहं द्विषधः कृनान् संसारेषु नाराधमान् क्षिपां यजश्रमशुभान् आसुरीष्वेव योनिषु आसुरीयोनिमा भन्नाः मूढा जन्मति जन्मनि मा प्राप्येयैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारनाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचारत्यात्मनः श्रेयः ततो याति परां गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्ममिहार्हसि ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसंवद्विभागयोगो नाम षोडशोऽध्यायः। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा दुःखा कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः।
यजन्ते सात्विका देवान्य यक्षरक्षांसि राजसाः परेतां भूतगणां शान्त्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं दप्यन्ते इदभो जनाः तम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्रामचेतसः माञ्चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वभिसर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं देशां भेदमिमं शृणु आयुस्सन्त्वपरलोलोक्य सुखप्रीतिविवर्धना रस्या स्निग्धा स्थिरा हृद्याः आहारा सात्विकप्रियाः कड्वं लवणाद्युष्णतीक्ष्ण वृक्षविधाहिनः आहारराजस्येष्ठा दुःखशोकामयप्रदाः यादयामङ्गदरसं भूतिपर्युषिधं च यत् उच्छिष्टमभिचामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यर्जुन विदिदृष्ट्यो ययुज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्ध्यायतु फलं दम्भार्थमपि चैवयत् युज्यते भरतश्रेष्ठ तयज्ञौ विद्धि राजसं विद्धिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धा विरहितयज्ञं तामसं परिचक्षते चेवद्विजगुरुब्रह्म्य भोजनं शौचमार्जवम् प्रमगिंचर्यमगिंसा च शारीरन्तपमुच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रेहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपमुच्यते मनः प्रसादः सौम्यत्वं मनोमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानभूजार्थं तपोतम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्च मध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः
परस्योत्सादनार्थं वा तत्तामसमुदाहृतं धातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्धानं सात्विकं स्मृतं यत् प्रत्युपकारार्थं फलमुत्तिष्य वा पुनः दीयते च परिक्लिष्टं तद्धानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशक ब्रह्मणस्त्रिविधः संवृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानत क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिना तदित्यनभिछन्धाय फलयज्ञतपः क्रियाः दानः क्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते परस्ते कर्मणि तथा सच्छब्दपातयुज्यते यज्ञे तपसि दाने च स्थितिः सस्थितिश्चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं तत्तं तपस्तत्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभागयोगो नाम सप्तदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यास योगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागौ विचक्षणाः त्याजन्तोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म तत्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरसत्तम
त्यागो हि पुरुषौ व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणा एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमं नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत् कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत् कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न त्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य ननु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक् विधं विविधश्च पृथक् श्रेष्ठाः दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वा विषयिमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिविधैव गुणभेदः प्रोच्यते गुणसंख्यानि यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्
त्वेन तु यज्ञानं नानाभावान् पृथक् विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसं यत् कृत्स्नवते कस्मिन् कार्ये सक्तमहैतुकम् अदत्वार्थवदल्पं च तत्तामसमुदाकृतं नियतं सर्गरहितम् आरागद्वेषः कृतम् अफलप्रेप्सु न कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सु न कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद् राजसमुदाकृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्घो नहौ बाधि धृत्युत्साहसमन्वितः सिद्धयो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेषु लुब्धो हिंसात्मको शुचिः हर्षलोषोगान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः षडो नैष्कृतिको रसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतैस्त्रविधं शृणु प्रोच्यमानमशेषेण पृथक् त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति मन्यते तमसा वृता सर्वधा सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रिय क्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्म कामात् धृत्यां धारयेऽर्जुन प्रसंगेन बलांशु धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिः सा पार्थ तामसी सुखं द्वितानीन्द्रिविधं शृणु मे भरतर्षभ अभसात्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजसम् विषयेन्द्रिययोगात् यत्तदग्रे मरुधोपमं परिणामे विषमिव
तत्सुखं राजसंवृतं यत्करे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमाधूतं तत्तामसमुदाकृतं न तदस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यतेभिः स्यात्त्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः श्रमोद्धमस्तपश्चौषं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजोधृतदाक्ष्यं युद्धे चाप्यबलाननं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिकौ रक्ष्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्याभिस्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्ति भूतानां येन सर्वमिदं ततं स्वकर्मणा तमपयश्य सिद्धिं विन्दति मानवः श्रेया स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वं नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमभिन्नत्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमा संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानन्नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युदस्य च विविक्तसेवी लघ्वाशी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं फलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतस्परसन्तात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिर्लभते परा भक्त्या मामभिजानाति यावान्यच्छामि तत्त्वतः ततो मां तत्त्वतो यज्ञात्वा विशते तदनन्तरं
सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यभाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् त्रियष्यसि अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योचयिति मन्यसे मिथ्यैष्यव्यवसाव्यस्ते प्रकृतिस्त्वान् नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्म तुन्येचसि यन्मोहात् करिष्यस्य वपशोभिदत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयः सर्वभूतानि यन्त्रारूढानि मायया तमेवं शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतदशेषेण यदेच्छसि तथा गुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृष्टमिति तदो वक्ष्यामि ते हितं मन्मना भवत्मग्धः मध्याजीमा नमस्कुरु मामे वैशसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते नादपस्काय न भक्ताय गदाचन न चाशुश्रुवे वाचं न च मां योऽभ्यसूयति य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्माद् अन्य प्रियतरो भुवि अध्येक्ष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनागम् इष्टस्यामिति मे मतिः श्रद्धावाननशूष्यश्च शृणुयादभियो नरग सोऽभिमुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पात त्वयैकाग्रेण चेतसा कच्चिज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोघस्मृतिर्लब्धा त्वत्प्रसादान्मया
अच्युत स्थितितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहौ वासुदेवस्य पार्थस्य च महात्मनः संवादमिदमश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्छ्रुवान् एतत् गुह्यमहं परं योगैयोगेश्वरात् कृष्णात् साक्षात् कथय स्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमध्यद्भुतं हरे विश्वमयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूरि ध्रुवानीतिर्मतिर्मम ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः।